ॐ महागणाधिपतये नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्मने बाहुव्यामुतते नमः यात इशु शिवतमा शिवं बभूवते धनुः शिवासरव्याया तव तया नो रुद्रं मृडया या ते रुद्रशिवा तनुरघोरा पापकासिनी तया नस्तनुवाशन्तमया गिरिशन्ताभि चाकसीः यामीशं गिरिशन्त हस्ते बिभिष्यस्तवे शिवां गिरित्रतां कुरु माहि गंसीः पुरुषं जगत् शिवेन वचसात्त्वा गिरिसा वदामसि यधानः सर्वमिज्जगद सुमना प्रथमो आही स सर्वा आं जम्बयः सर्वा यातु धान्यः असो यस्ताम्रो अरुणवुत बभ्रुः सुमङ्गलः ये चेमागं रुद्रा अभितो दिक्षुः सहस्रस्वसो वैशागं हेड इमहे असो यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन् नु दृशन्नुदहार्यः उतैनं विश्वा भूतानिश मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वा तेभ्यो तेभ्योऽकरं नमः प्रमुञ्च धन्वनस्तभयरोर्रार्नियोर्जां याश्च ते हस्त इषवः पराता भगवो वप अवतच्च धनुस्त्वगं सहस्राक्षसतेषु दे निसीर्यशल्यानां मुखा शिवोऽशुमना भव ज्युम् धनुः कवर्धिनो विशल्यो बाणवागम् उता अने सन्नस्येषव आभुरस्य निषङ्गदिः या ते हेतुर्मीडुष्टमहस्ते बभूव ते धनुः विस्मृतस्य मयक्ष्मया परिम्भुजा नमस्ते अस्त्वायुधाय नातताय दृष्टवे